व्रजेश्वरः शौरिवजः निशम्य समाव्रजन् अध्वनि बीदचेदाः निःशेषतरुं निरीक्ष्य कञ्चिद् पदार्थं शरणं गतः त्वां। व्रजेश्वरशौरिवजो निशम्य समाव्रजन्नध्वनिबीदचेदा निःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वां। निशम्य गोपीवचनाद् उदन्तं सर्वे अपि गोपा भयविस्मयान्ताः त्वत्पादितं घोर पिशाचदेहं देहुः विदूरे अद कुडारकृतम्। निशम्य गोपीवचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्ता त्वत्पादितं घोरपिशाचदेहं देहोर्विदूरेद कुडारकृतम्। त्वद् पीतपूतस्तन तद् शरीराद् समुच्चलन् उच्चतरः हि धूमः त्वत्पीतपूतस्तनदशरीराद् समुच्चलन्नुच्चतरो हि धूमा। शङ्काम् अदाद् आगरवः किम् एषा किं चान्तनः गौल्गुलवः अथवा इति। शङ्काम् अदाद् आगरव किमेषा किं चान्तनो गौल्गुलवोऽथवेति। त्वत्पीतपूतस्तनदशरीराद् समुच्चलन्नुच्चतरो हि धूमा। शङ्कामदादागरव किमेषा किं चान्दनो गौल्गुलवोऽथवेति। मदङ्क सङ्गस्य फलं न दूरे। मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद् भवताम् अपि स्यात् इति उल्लभन् इत्युल्लभन् वल्लवतल्लजेभ्यः त्वं पूतनाम् आधनुदाः सुगन्धिं। पूतनामादनुदा सुगन्धिं। मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद् भवतामपि स्यात् इत्युल्लभन् वल्लवतल्लजेभ्यः त्वं पूतनामादनुदा सुगन्धिम्। चित्रं पिशाच्या न हतः कुमारः चित्रं पुरा एव अघति शौरिनेदं। चित्रं पिशाच्या न हतः कुमार चित्रं पुरैवागति शौरिनेदम् इति प्रशंसन् किल गोपलोको भवन्मुख आलोकरसे न्यमाङ्क्षीद् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसे न्यमाङ्क्षीद्। चित्रं पिशाच्या न हतः कुमार चित्रं
पुत्रं पुरैवागदिशौरिनेदुम् इति प्रशंसन् किल गोपलोको भवन्मुगालोकरसेन्यमाङ्क्षीत् दिने दिने अद प्रतिवृद्धलक्ष्मी अक्षीणं माङ्गल्यशतः व्रजोऽयं भवन् निवासाद् अयि वासुदेवा प्रमोदसान्द्रः परितः विरेजे दिने दिनेद प्रतिवृद्धलक्ष्मी अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादयि वासुदेवा प्रमोदसान्द्रा परितो विरेजे गृहेषु ते कोमलरूपहासम् इदः कदा सङ्कुलिताः कमन्यः गृहेषु ते कोमलरूपहासम् इदः कदा सङ्कुलिता कमन्या वृत्तेषु कृत्येषु भवन् निरीक्षा समागताः प्रत्यहम् अत्यनन्दन् वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहासम् इदः कदा सङ्कुलिता कमन्या वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन अहो कुमारो मयि दत्तदृष्टे स्मितं कृतं मां प्रतिवत्सकेन एहि माम् इति उपसार्यपाणि त्वयि ईश किं न कृतं वधूभिः एहि माम् इति उपसार्यपाणि एहि मामित्युपसार्यपाणि त्वयीश किं न कृतं वधूभिः अहो कुमारो मयि दत्तदृष्टे स्मितं कृतं मां प्रतिवत्सकेन एहि मामित्युपसार्यपाणि त्वयीश किं न कृतं वधूभिः भवद् वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीदः त्वम् आदाम्रसरोजमाला व्यालम्बिलोलम्बतुलाम् अलासि नीदस्त्वमादाम्रसरोजमाला व्यालम्बिलोलम्बतुलामलासि भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीदस्त्वमादाम्रसरोजमाला व्यालम्बिलोलम्बतुलामलासि निपाययन्ति स्तनम् अङ्गगं त्वाम् निपाययन्ति स्तनमङ्गगं त्वां विलोकयन्ति वदनं हसन्ति विलोकयन्ति वदनं हसन्ति दशां यशोदा कदमां न भेजे दशां यशोदा कदमां न भेजे स तादृशः पाहि हरे
गदाद् मां सतादृश पाहि हरे गदान् मां निपाययन्ति स्तनमङ्गगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कदमां न भेजे सतादृश पाहि हरे गदान् माम्।